श्री मनसादेव्यै नमः। श्री नारायण उवाच, श्रूयतं मनसाख्यानं यच्छ्रुतं धर्मवक्त्रतः, सा च कन्या भगवती कश्यपस्य च मानसी, तेनैव मनसा देवी मनसाया च दिव्यति, मनसा ध्यायते या च परमात्मानं ईश्वरं, तेन सा मनसा देवी तेन योगेन दिव्यति, आत्मरामा च सा देवी वैष्णवी सिद्धयोगिनी, त्रियुगं च तपस्तप्त्वा कृष्णस्य परमात्मनः, जरत्कारु शरीरं च दृष्ट्वा यत्क्षीणमीश्वरः, गोपीपतिर्नाम चक्रे जरत्कारोरिति प्रभुः, वाञ्छितं च ददौ तस्यै कृपया च कृपानिधिः, पूजां च कारयामास चकार च स्वयं प्रभुः, स्वर्गे च नागलोके च पृथिव्यां ब्रह्मलोकतः, वृषं जगत्सु गौरी सा सुन्दरी च मनोहरा, जगद्गौरीति विख्याता तेन सा पूजिता सती, शिवशिष्या च सा देवी तेन शैवी प्रकीर्तिता, विष्णुभक्ता अतीव शश्वद वैष्णवी तेन कीर्तिता, नागानं प्राणरक्षित्री यज्ञपारीक्षितस्य च, नागेश्वरीति विख्याता सा नागभगिनीति च, विषं समहर्तु ईशाया तेन विषहरिस्मृता, सिद्धियोगं हरात्प्राप तेन सा सिद्धयोगिनी, महाज्ञानं च योगं च मृतसञ्जीवनीं परां, महाज्ञानयुतं तं च प्रवदन्ति मनीषिणः, आस्तिकस्य मुनीन्द्रस्य माता सापि तपस्विनी, आस्तिकमाता विज्ञाता जगत्यं सुप्रतिष्ठिता, प्रिया मुनेः जरत्कारुः मुनीन्द्रस्य महात्मनः, योगिनी विश्वपूज्यस्य जगत्कारु प्रिया ततः, जगत्कारुः जगद्गौरी मनसा सिद्धयोगिनी, वैष्णवी नागभगिनी शैवी नागेश्वरी तथा, जरत्कारु प्रिया आस्तिक माता विषहरेति च, महाज्ञानयुता चैव सा देवी विश्वपूजिता। द्वादशैतानि नामानि पूजाकाले तु यः पठेद् तस्य नागभयं नास्ति, तस्य वंशोद्भवस्य च, नागभीते च शयने, नागग्रस्ते च मन्दिरे, नागशोभे महादुर्गे, नागवेष्टित विग्रहे, इदं स्तोत्रं पठित्वा तु मुच्यते नात्र संशयः, नित्यं पठेत् यः तं दृष्ट्वा नागवर्गः पलायते, दशलक्ष चपे नैव स्तोत्रसिद्धिः भवेत् नृणां, स्तोत्रसिद्धिः भवेत् यस्य सविषं भोक्तुम् ईश्वरः, नागश्च भूषणं कृत्वा स भवेत् नागवाहनः, नागासनो नागतल्पो महासिद्धो भवेत् नरः, अन्ते च विष्णुना सार्धं क्रीडत्येव दिवा निशम्। श्री देवी भागवत महापुराणे श्री मनसा देवी स्तोत्रम् संपूर्णम्।